పసుపు పట్టుకురాపా. जय गणेश महाराज की। सर्वेभ्यो महाजनेभ्यो महाब्राह्मणेभ्यो नमः। ब्रह्मणः द्वितीय परार्थे श्वेतवराकल्पे वैवस्वर्मन्त्रे कलियुगे जम्बोद्वीपे भद्रखण्डे दक्षिणदिग्भागे श्रीशैलईशान्यप्रदेशे कृष्णा गोदावर्योर्मध्यदेशे श्रीमहापार्वतीपुत्रः श्री महागणपति सन्निधौ अस्मिन् वर्तमान व्यवहारिक चांद्रमानेन स्वस्ति श्री गौरवसंवत्सरे भाद्रपदमासे शुक्लपक्षे शुभऋतौ शुभवासरे शुभनक्षत्रे शुभयोगे शुभगणन एवं गुण विशेषण विशिष्टास्य युगलसहस्रनामस्य श्रीमान् श्रीवत्सवमहोत्सवस्य कारंपूडी संजीवराजमनामस्य ओम विजयराजनामस्य सहस्रनामस्य रामचरण जयराजनामस्य शरणमादिगोत्रोद्भवस्य श्रीमान् कौण्डिल्यमादिगोत्रोद्भवस्य कुलशिल्पमनामस्य श्रीनिवासनामस्य वैद्यनामस्य वंशीनामस्य श्रीनेकनामस्य वाणिज्यमहोत्सवस्य वंशसारंगपालनामस्य विजयनामस्य किरणमयनामस्य जगदीपनामस्य श्रीमान् अभिक्षमादिमहोत्सवस्य वट्नाल विजयनामस्य मुरलीकृष्णनामस्य रजितनामस्य शरण तेजनामस्य पूजितनामस्य श्रीमान् चित्रमादिगोत्रोद्भवस्य वीरभिक्षपतिनामस्य उमादेवीनामस्य वरजनामस्य ऊर्ध्वासुरगोत्रोद्भवस्य अमूल्यसम्पन्नामस्य सवितनामस्य साईकुमारनामस्य गोदेलनामस्य देवशान्तनामस्य गोष्पण्डयादिगिरिनाचलप्रकाशनामस्य कलावतीनामस्य श्रीमान् पाण्डवगोत्रोद्भवस्य माधुरसूर्यनामस्य साधुसम्पत्नामस्य रमादेवीनामस्य विनयनामस्य पौरुषमादिगोत्रोद्भवस्य आर्यनवीनकुमारनामस्य स्वप्ननामस्य सान्विकनामस्य मल्यालगोत्रोद्भवस्य पिण्यशोकनामस्य अनितनामस्य वर्षितनामस्य उत्तेजनामस्य जमदग्निगोत्रोद्भवस्य मधुश्रीनिवासनामस्य लावण्यनामस्य मनुष्यनामस्य माधवनामस्य श्रीमान् शुद्धा